ससागरजलम् हित्वा बभूवाभ्युत्थितस्तदा यथा जलधरम् हित्वा दीप्तरश्निर्दिवाकरः स महात्मा मुहूर्तेन पर्वतस्सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भनिभैः शृङ्गैः स किन्नरमहोरगैः आदित्योदयसङ्काशैः आलिखद्भिरिवाम्बरम् सप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशम् शस्त्रसङ्काशम् अभवत्काञ्चनप्रभम् जातरूपमयैः शृङ्गैः भ्राजमानैः स्वयम् प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन हनूमानग्रतः स्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः स्वतमुच्छ्रितमत्यर्थम् महावेगो महाकपिः उरसापातयामास जीमूतमिव मारुतः स तथापातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननन्द च तमाकाशगतम् वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यम् अब्रवीत्पर्वतः कपिम् मानुषम् धारयन् रूपमात्मनः शिखरे स्थितः दुष्करम् कृतवान् कर्म त्वमिदम् वानरोत्तम निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् राघवस्य कुले जातैः उदधिः परिवर्धितः स त्वाम् रमहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयम् त्वत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः तिष्ठ त्वम् कपिशाद्रूल मयि विश्रम्य गम्यताम् योजनानाम् शतम् चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषम् प्रक्रमतामिति तदिदम् गन्धवत्स्वादुकन्दमूलफलम् बहु तदास्वाद्य हरिश्रेष्ठ विश्रान्तोऽनुगमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवङ्गामारुतात्मज तेषाम् मुख्यतमम् मन्ये त्वामहम् कपिकुञ्जर अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मम् जिज्ञासमानेन किम् पुनस्त्वादृशो महान् त्वम् हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञ पूजाम् प्राप्नोति मारुतः तस्मात् त्वम् पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वम् कृतयुगे तात पर्वताः
पक्षिणो भवन् ते हि जग्मुद्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयम् जन्मुः तेषाम् पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानाम् शतक्रतुः पक्षांश्चिच्छेदवज्रेण तत्र तत्र सहस्रशः स मामुपागतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहम् सहसाक्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तम गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहम् मानयामि त्वाम् मान्यो हि मम मारुतः त्वया मे येष सम्बन्धः कपिमुख्यमहागुणः तस्मिन्नेवम् गते कार्ये सागरस्य ममैव च प्रीतिम् प्रीतमनाः कर्तुम् त्वमर्हसि महाकपि श्रमम् मोक्षय पूजाम् च लुहाणकपिसत्तम प्रीतिम् च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिः श्रेष्ठः तम् नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेशोपनीयताम् त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरे इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्याम् बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः अथोर्ध्वम् दूरमुत्प्लुत्य हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगाम विमलेऽम्बरे भूयश्चोर्ध्वम् गतिम् प्राप्य गिरिम् तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेऽम्बरे तद्द्वितीयम् हनुमतो दृष्ट्वा कर्म सुदुष्करम् प्रशशंसुरसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टाः तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनम् धीमान् परितोषात् सगद्गदम् सुनाभम् पर्वतश्रेष्ठम् स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् साह्यम् कृतम् ते सुमहद्विक्रान्तस्य हनूमतः क्रमतो योजनशतम् निर्भयस्य भये सति रामस्यैष हि दूत्येन याति दशरथेर्हरिः सत्क्रियाम् कुर्वता तस्य तोषितोऽस्मि दृढम् त्वया ततः प्रहर्षमगमत् विपुलम् पर्वतोत्तमः
देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम्। स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनुमांश्च मुहूर्तेन व्यतिचक्रामसागरम्। ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशाम् सुरसाम् नागमातरम्। अयम् वतात्मजः श्रीमान् प्लवते सागरोपरि हनुमान्नामतस्य त्वम् मुहूर्तम् विघ्नमाचर। राक्षसम् रूपमास्थाय सुघोरम् पर्वतोपमम् दंष्ट्राकराळम् पिङ्गाक्षम् वक्त्रम् कृत्वा नभः समम्। बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् त्वाम् विजीष्यत्युपायेन विषादम् वागमिष्यति। एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः। विकृतं च विरूपं च सर्वस्य च भयावहं लवमानं हनूमन्तं आवृत्येदमुवाचः। मम भक्षः प्रदिष्टत्वम् ईश्वरैर्वानरंशभ अहं त्वाम् भक्षयिष्यामि प्रविशेदम् ममाननम्। एवमुक्तः सुरसया प्राञ्जलिर्वानरंशभः प्रहृष्टवदनः श्रीमान् इदम् वचनमब्रवीत्।